अथ चतुर्थोऽध्यायः सूत उवाच अथ वैष्णवचित्तेषु दृष्ट्वा भक्तिमलौकिकीं निजलोकं परित्यज्य भगवान् भक्तवत्सलः वनमालीघनश्यामः पीतवासा मनोहरः काञ्चीकलापरुचिरोल्लसन्मुकुटकुण्डलः त्रिभङ्गललितश्चारु कौस्तुभेन विराजितः कोटिमन्मथलावण्यो हरिचन्दनचर्चितः परमानन्दचिन्मूर्तिः मधुरो मुरलीधरः आविवेशस्वभक्तानां हृदयान्यमलानि च वैकुण्ठवासिनो ये च वैष्णवा उद्धवादयः तत्कथा श्रवणार्थं ते गूढरूपेण संस्थिताः तदा जय जया रावो रसपुष्टिरलौकिकी चूर्णप्रसूनवृष्टिश्च मुहुःशङ्खरवोऽप्यभूत् तत्सभा संस्थितानां च देहगेहात्मविस्मृतिः दृष्ट्वा च तन्मयावस्थां नारदो वाक्यमब्रवीत् अलौकिकोऽयं महिमा मुनीश्वराः सप्ताहजन्योऽद्य विलोकितो मया मूढाषठा ये पशुपक्षिणोऽत्र सर्वेऽपि निष्पापतमा भवन्ति अतो नृलोकेन नु नास्ति किञ्चित् चित्तस्य शोधाय कलौ पवित्रम् अघौघविध्वंसकरं तथैव कथा समानं भुवि नास्ति चान्यत् के विशुध्यन्ति वदन्तु मह्यं सप्ताहयज्ञेन कथामयेन कृपालुभिर्लोकहितं विचार्य प्रकाशितः कोऽपि नवीनमार्गः कुमारा ऊचुः ये मानवाः पापकृतस्तु सर्वदा सदा दुराचाररता विमार्गगाः क्रोधाग्निदग्धाः कुटिलाश्च कामिनः सप्ताहयज्ञेन कलौ पुनन्ति ते सत्येन हीना पितृमातुदूषकाः तृष्णाकुलाश्चाश्रमधर्मवर्जिताः ये दाम्बिका मत्सरिणोऽपि हिंसकाः सप्ताहयज्ञेन कलौ पुनन्ति ते पञ्चोग्रपापाश्चलछद्मकारिणः क्रूराः पिशाचा इव निर्दयाश्रये ब्रह्मस्वपुष्टा व्यभिचारकारिणः सप्ताहयज्ञेन कलौ पुनन्ति ते कायेन वाचा मनसापि पातकं नित्यं प्रकुर्वन्ति षठा हठेन ये परस्वपुष्टा मलिना दुराशयाः सप्ताहयज्ञेन कलौ पुनन्ति ते अत्र ते कीर्तयिष्याम इतिहासं पुरातनं यस्य श्रवणमात्रेण पापहानिः प्रजायते तुङ्गभद्रातटे पूर्वम् अभूत्पत्तनमुत्तमं यत्र वर्णासुधर्मेण सत्यसत्कर्म तत्पराः आत्मदेवः पुरे तस्मिन् सर्ववेदविशारदः श्रौतस्मार्तेषु निष्णातो द्वितीय इव भास्करः भिक्षुको वित्तवाल्लोके तत्प्रिया धुन्धुली स्मृता स्ववाक्यस्थापिका नित्यं सुन्दरी सुकुलोद्भवा लोकवार्तारता क्रूरा प्रायशो बहुजल्पिका शूरा च गृहकृत्येषु कृपणा कलह प्रिया एवं निवसतो प्रेम्णा दम्पत्योरममाणयोः अर्थात् कामस्तयोरासन् न सुखाय गृहादिकं पश्चाधर्मा समारब्धाः ताभ्यां सन्तानहेतवे गोभो हिरण्यवासांसि दीनेभ्यो यच्छतः सदा धनार्धं धर्ममार्गेण ताभ्यां नीतं तथापि च न पुत्रो नापि वा पुत्री ततश्चिन्तातुरो भृशम् एकदा सद्विजो दुःखात् गृहं त्यक्त्वा वनं गतः मध्याह्ने तृषितो जातः तडागं समुपेयिवान् पीत्वा जलं निषण्णस्तु प्रजा दुःखेन कर्षितः मुहूर्तादपि तत्रैव सन्न्यासी कश्चिदागतः दृष्ट्वा पीतजलं तं तु विप्रो यातस्तदन्तिकं नत्वा च पादयोस्तस्य निःश्वसन् संस्थितः पुरः
यतिरुवाच कथं रोदिषि विप्रत्वं का ते चिन्ता बलीयसि वदत्वं सत्वरं मह्यं स्वस्य दुःखस्य कारणं ब्राह्मण उवाच किं ब्रवीमिरिषे दुःखं पूर्वपापेन सञ्चितं मदीया पूर्वजास्तोयं कपोष्णमुपभुञ्जते मद्दत्तं नैव गृह्णन्ति प्रीत्या देवा द्विजातयः प्रजा दुःखेन शून्योऽहं प्राणां त्यक्तुमिहागतः दिग्जीवितं प्रजाहीनं दिग्गृहं च प्रजां विना दिग्धनं चानपत्यस्य दिक्कुलं सन्ततिं विना पाल्यते यामया धेनुः सा वन्ध्या सर्वथा भवेत् यो मया रोपितो वृक्षः सोऽपि वन्धत्वमाश्रयेत् यत्फलं मद्गृहायातं तच्च शीघ्रं विनश्यति निर्भाग्यस्यानपत्यस्य किमतो जीवितेन मे इत्युक्त्वा सरुरोदोच्चैः तत्पार्श्वं दुःखपीडितः तदा तस्य यतेश्चित्ते करुणाभूद्गरीयसे तद्बालाक्षरमालां च वाचयामास योगवान् सर्वं ज्ञात्वा यतिः पश्चात् विप्रमोचे स विस्तरम् यतिरुवाच मुञ्चा ज्ञानं प्रजारूपं बलिष्ठा कर्मणो गतिः विवेकं तु समासाद्य त्यज संसारवासना शृणु विप्रमया तेद्य प्रारब्धं तु विलोकितं सप्तजन्मावधि तव पुत्रो नैव च नैव च सन्तते सगरो दुःखम् अवापाङ्गः पुरा तथा रे मुञ्चाद्य कुटुम्बाशां सन्न्यासे सर्वथा सुखम् ब्राह्मण उवाच विवेकेन भवेत् किं मे पुत्रं देहि बलादपि नो चेत् त्यजाम्यहं प्राणां त्वदग्रे शोकमूर्छितः पुत्रादिसुखहीनोऽयं सन्न्यासशुष्क एव हि गृहस्थः सरसो लोके पुत्रपौत्रसमन्वितः इति विप्राग्रहं दृष्ट्वा प्राब्रवीत् स तपोधनः चित्रकेतुर्गतः कष्टं विधिलेखविमार्जनात् न यास्यसि सुखं पुत्रात् यथा दैव हतोद्यमः अतो हठेन युक्तोऽसि ह्यर्तिनं किं वदाम्यहं तस्याग्रहं समालोक्य फलमेकं स दत्तवान् इदं भक्षय पत्न्या त्वं ततः पुत्रो भविष्यति सत्यं शौचं दयादानम् एकभक्तं तु भोजनं वर्षावधि स्त्रिया कार्यं तेन पुत्रोऽति निर्मलः एवमुक्त्वा ययौ योगी विप्रस्तु गृहमागतः पत्न्या पाणौ फलं दत्त्वा स्वयं यातस्तु कुत्रचित् तरुणी कुटिला तस्य सख्यग्रे चरुरोदः अहो चिन्ता ममोत्पन्ना फलं चाहं न भक्षये फलभक्षेण गर्भस्यात् गर्भेणोदरवृद्धिता स्वल्पभक्षं ततो शक्तिः गृहकार्यं कथं भवेत् दैवा धाटि व्रजेद् ग्रामे पलायेद् गर्भिणी कथम् शुकवन्निवसेद् गर्भः तं कुक्षे कथमुत्सृजेत् निर्यच्छेदागतो गर्भः तदा मे मरणं भवेत् प्रसूतौ दारुणं दुःखं सुकुमारी कथं सहे मन्दायामयि सर्वस्वं न नान्दा संहरेत्तदा सत्यशौचादिनियमो दुराराध्यः स दृश्यते लालने पालने दुःखं प्रसूतायाश्च वर्तते वन्ध्या वा विधवा नारी सुखिनी चेति मे मतिः एवं कुतर्कयोगेन तत्फलं नैव भक्षितं पत्या पृष्टं फलं भुक्तं भुक्तं चेति तयेरितम् एकदा भगिनी तस्याः तद्गृहं स्वेच्छया गता तदग्रे कथितं सर्वं चिन्तेयं महती मे दुर्बला तेन दुःखेन यनुजे करवाणि किं साब्रवी मम गर्भोऽस्ति तं दास्यामि प्रसूतितः तावत्कालं स गर्भेव गुप्ता तिष्ठ गृहे सुखं वित्तं त्वं मत्पतेर्यच्छ स ते दास्यति बालकम्
षाण्मासिको मृतो बाल इति लोको वदिष्यति तं बालं पोषयिष्यामि नित्यमागत्यते गृहे फलमर्पयदेन्वै त्वं परीक्षार्थं तु साम्प्रतं तत्तदाचरितं सर्वं तथैव स्त्री स्वभावतः अत कालेन सा नारी प्रसूता बालकं तदा आनीय जनको बालं रहस्ये धुन्धुलीं ददौ तया च कथितं भर्त्रे प्रसूतः सुखमर्भक्तः लोकस्य सुखमुत्पन्नम् आत्मदेव प्रचोदयात् ददौ दानं द्विजातेभ्यो जातकर्म विधाय च गीतवादित्रघोषोऽभूत् तद्वारे मङ्गलं बहु भर्तुरग्रे ब्रवीद्वाक्यं स्तन्यं नास्ति कुचे मम अन्यस्तन्येन निर्दुग्धा कथं पुष्णामि बालकम् मत्स्वसुश्च प्रसूताय मृतो बालस्तु वर्तते तामाकार्य गृहे रक्ष सातेर्भं पोषयिष्यति पतिना तत्कृतं सर्वं पुत्ररक्षणहेतवे पुत्रस्य धुन्दुकारीति नाम मात्रा प्रतिष्ठितं त्रिमासे निर्गते चाथ साधेनुः सुषुवेर्भकं सर्वाङ्गसुन्दरं दिव्यं निर्मलं कनकप्रभम् दृष्ट्वा प्रसन्नो विप्रस्तु संस्कारान् स्वयमाददे मत्वाश्चर्यं जना सर्वे दिदृक्षार्थं समागताः भाग्योदयोऽधुना जात आत्मदेवस्य पश्यत देवा बालः प्रसूतस्तु देवरूपीति कौतुकं न ज्ञातं तद्रहस्यं तु केनापि विधियोगतः गोकर्णं तं सुतं दृष्ट्वा गोकर्णं नाम चाकरोत् कियत्कालेन तौ जातौ तरुणौ तनयाबुभौ गोकर्णः पण्डितो ज्ञानी दुन्दुकारी महाखलः स्नानशौचक्रियाहीनो दुर्भक्षी क्रोधवर्धितः दुष्परिग्रहकर्ता च शवहस्तेन भोजनं चौरः सर्वजनद्वेषी परवेश्मप्रदीपकः लालनायार्भकान् धृत्वा सद्यः कूपे न्यपातयत् हिंसकः शस्त्रधारी च दीनान्धानां प्रपीडकः चाण्डालाभिरतो नित्यं पाशहस्तश्वसङ्गतः तेन वेश्याकुसङ्गेन पित्रं वित्तं तु नाशितम् एकदा पितरौ ताड्य पात्राणि स्वयमाहरत् तत्पिता कृपणः प्रोचैः धनहीनोरुरोदः वन्द्यत्वं तु समीचीनं कुपुत्रो दुःखदायकः क्व तिष्ठामि क्व गच्छामि को मे दुःखं व्यपोहयेत् प्राणान् त्यजामि दुःखेन हा कष्टं मम संस्थितं तदानीं तु समागत्य गोकर्णो ज्ञानसंयुतः बोधयामास जनकं वैराग्यं परिदर्शयन् असारः खलु संसारो दुःखरूपी विमोहकः सुतः कस्य धनं कस्य स्नेहवान् ज्वलते निशं न चेन्द्रस्य सुखं किञ्चन न सुखं चक्रवर्तिनः सुखमस्ति विरक्तस्य मुनेरेकान्तजीविनः मुञ्चाज्ञानं प्रजारूपं मोहतो नरके गतिः निपतिष्यति देहोऽयं सर्वं त्यक्त्वा वनं व्रज तद्वाक्यं तु समाकर्ण्य तन्तुकामः पिता ब्रवीत् किं कर्तव्यं वने तात तत्त्वं वद सविस्तरम् अन्धकूपे स्नेहपाशे बद्धः पङ्गुरहंशतः कर्मणा पतितो नूनं मामुद्धर दयानिधे गोकर्ण उवाच देहेऽस्ति मां सरुदिरेऽभिमतिं त्यज त्वं जायासुतादिषु सदा ममतां विमुञ्च पश्यानिशं जगदिदं क्षणभङ्गनिष्ठं वैराग्यरागरसिको भव भक्तिनिष्ठः धर्मं भजस्व सततं त्यज लोकधर्मान् सेवस्व साधुपुरुषान् जहि कामतृष्णा अन्यस्य दोषगुणचिन्तनमाशु मुक्त्वा सेवाकतारसमहो नितरां पिबत्वम् एवं सुतोक्तिवशतोऽपि गृहं विहाय यातो वनं स्थिरमतिर्गतषष्टिवर्षः युक्तो हरेरनुदिनं परिचर्ययासौ श्रीकृष्णमापनीयतं दशमस्य पाठात्।
इति श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवतमाहात्म्ये विप्रमोक्षो नाम चतुर्थोऽध्यायः सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्दा गोविन्दा गोपिका जीवनस्मरणं गोविन्दा गोविन्दा नारायण अखिलगुरो भगवन्नमस्ते श्रीकृष्णार्पणमस्तु।